कस्त्वं शिशो कस्य कुतोऽसि गन्ता किं नाम ते त्वं कुत आगतोऽसि एतन्मयोक्तं वद चार्भकत्वं मत्प्रीतये प्रीतिविवर्धनोऽसि। हस्तामलक उवाच नाहं मनुष्यो न च देवयक्षौ न ब्राह्मणक्षत्रियवैश्यशूद्राः न ब्रह्मचारी न गृहीवनस्थः भिक्षुर्न चाहं निजबोधरूपः। निमित्तं मनश्चक्षुरादिप्रवृत्तौ निरस्ताखिलोपाधियाकाशकल्पः रविर्लोकचेष्टानिमित्तं यथा यः स नित्योपलब्धिस्वरूपोऽहमात्मा। यमग्न्युष्णवन्नित्यबोधस्वरूपं मनश्चक्षुरादीन्यबोधात्मकानि प्रवर्तन्त आश्रित्य निष्कम्पमेकं स नित्योपलब्धिस्वरूपोऽहमात्मा। मुखाभासको दर्पणे दृश्यमानः मुखत्वात् पृथक्त्वेन नैवास्ति वस्तु चिदाभासकोऽधीषु जीवोऽपि तद्वत् स नित्योपलब्धिस्वरूपोऽहमात्मा। यथा दर्पणाभाव आभासहानौ मुखं विद्यते कल्पनाहीनम् एकं तथा धीवियोगे निराभासको यः स नित्योपलब्धिस्वरूपोऽहमात्मा। मनश्चक्षुरादेर्वियुक्तः स्वयं यः मनश्चक्षुरादेर्मनश्चक्षुरादिः मनश्चक्षुरादेरगम्यस्वरूपः स नित्योपलब्धिस्वरूपोऽहमात्मा। य एको विभाति स्वतः शुद्धचेताः प्रकाशस्वरूपोऽपि नानेवधीषु शरावोदकस्थो यथा भानुरेकः स नित्योपलब्धिस्वरूपोऽहमात्मा। यथानेकचक्षुः प्रकाशो रविर्न क्रमेण प्रकाशीकरोति प्रकाश्यम् अनेकाधियो यस्तथैकः प्रबोधः स नित्योपलब्धिस्वरूपोऽहमात्मा। विवस्वत्प्रभातं यथा रूपमक्षं प्रगृह्णाति नाभातमेवं विवस्वान् यदाभात आभासयत्यक्षमेकः स नित्योपलब्धिस्वरूपोऽहमात्मा। यथा सूर्य एकोऽप्स्वनेकश्चलासु स्थिरास्वप्यनन्वग्विभाव्यस्वरूपः चलासु प्रभिन्नासु धीष्वेवमेकः स नित्योपलब्धिस्वरूपोऽहमात्मा। घनच्छन्नदृष्टिर्घनच्छन्नमर्कं यथा निष्प्रभं मन्यते चातिमूढः तथाद्बद्धवद्भाति यो मूढदृष्टेः स नित्योपलब्धिस्वरूपोऽहमात्मा। समस्तेषु वस्तुष्वनुस्यूतमेकं समस्तानि वस्तूनि यन्न स्पृशन्ति वियद्वत्सदा शुद्धमच्छस्वरूपः स नित्योपलब्धिस्वरूपोऽहमात्मा। उपाधौ यथा भेदता सन्मणीनां तथा भेदता बुद्धिभेदेषु तेऽपि यथा चन्द्रिकाणां जले चञ्चलत्वं तथा चञ्चलत्वं तवापीह विष्णो स नित्योपलब्धिस्वरूपोऽहमात्मा। स नित्योपलब्धिस्वरूपोऽहमात्मा। स नित्योपलब्धिस्वरूपोऽहमात्मा।